ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। निवारितास्तेन महीतलेखिले निरीतिभावं गमितेति वृष्टयः लव सेकंड निवारितास्तेन महीतलेखिले निवारितास्तेन महीतलेखिले निवारितास्तेन महीतलेखिले निरीतिभावं गमितेति वृष्टयः निरीति भावं गमितेति वृष्टयः निरीति भावं गमितेति वृष्टयः न तत्यजुर्नूनमनन्य अनन्य संश्रयाः न तत् यजुर्नूनमनन्यसंश्रयाः न तत् यजुर्नूनमनन्यसंश्रयाः प्रतीपभूपाल मृगीदृशां दृशः मृमीदृशां दृशः मृमीदृशां दृशः हम्म निवारिताः तेन मही महीतले हम्म अखिले हम्म निरीतिभावं आ, गमिते गमिते हम्म आ, अति अतिवृष्टयः अतिवृष्टयः न तद्यजुर्नूनं तत्यजुः तत् यजुः तत्यजुः नूनं तत्यजुः हम्म नूनं अनन्यसंश्रयाः प्रतीप प्रतीपभूपालं हम्म दीपभूपालं ऋमीदृशां दीपभू दीपभूपाल ऋमीदृशां मृगी तदेव प्रतीपभूपाल मृगीदृशां आ, प्रतीपभूपालमृमीदृशाम् ओ मृगी खलु। मृगीदृशां अस्तु ओ तत्र मा इति किमर्थं दृश्यते इति न जानामि दृशः हम्म न तत्यजुः न न तत् यजुः तत्यजुः नाम किं न त्यक्तवन्तः इत्यर्थः न त्यक्तवन्तः हम्म आम्, केन त्यक्तवन्तः काः काः न त्यक्तवन्तः ताः काः ताः आ, संश्रयाः अनन्यसंश्रयाः अनन्यसंश्रयाः न तत्यजुः अह अतिवृष्टयः न तत्यजुः अतिवृष्टयः न अनन्य न संशयाः तत्यजुः सत्यः न तत्यजुः अनन्यसंश्रयाः इत्युक्ते सत्यः सत्यः नाम सति सति इति ओ उच्यते सत्यः हा। आ, काः न न तत्यजुः आ, तोपि बभूव दृशः न दृशः तत्यजुः आ, आ, दृशः न तत्यजुः दृशः न तत्यजुः कासां दृशः प्रतीपभूपालमृगीदृशां हम्म दृशः आ, न तत्यजुः हा। अ, नूनं न तत्यजुः इति हम्म, पुनः न्यूनं न तत्यजुः
तर्हि एतावता किम् आगतम्? अतिवृष्टयः अनन्यसंश्रिताः सत्यः प्रतीपभूपालमृगीदृशां दृशः नूनं न तत्यजुः। जातम्। इदानीं अ, अ, निवारिताः इत्यपि अतिवृष्टयः निवारिताः। अस्तु। अ, नाम आसन् इति वक्तव्यं वस्तुगत्या। निवारिताः आसन्। हम्म। अहमेव वदामि। तेन नाम नलेन तेन अखिले महीतले निरीतिभावं गमिते सति अ, तेन अखिले महीतले निरीतिभावं गमिते सति अतिवृष्टयः निवारिताः आसन्। पुनः निवारिताः अतिवृष्टयः अथवा गमिते सति निवारिताः अतिवृष्टयः अनन्यसंश्रयाः सत्यः प्रतीपभूपालमृगीदृशां दृशः न तत्यजुः। नूनं न तत्यजुः। पुनः एकवारं वक्तुं शक्नोति वा? तेन अखिले महीतले निरीतिभावं गमिते सति अ? निरीतिभावं गमिते सति निवारिताः अतिवृष्टयः अनन्यसंश्रयाः सत्यः प्रतीपभूपालमृगीदृशां दृशः न तत्यजुः। नूनं न तत्यजुः। तेन अखिले महीतले हम्म आ, निरीतिभावं गमिते सति हम्म आ, निवारिताः अतिवृष्टयः आ, प्रतीपभूपालम् अनन्यसंश्रयाः सत्यः। आ, अनन्यसंशयः सत्यः आ, प्रतीपभूपालमृगीदृशां दृशः हम्म नूनं न तत्यजुः। हम्म अत्र किमुच्यते इत्युक्तौ तेन नलेन अखिले महीतले, अखिले नाम किं? समग्रे नाम समस्ते, समस्तमहीतले नाम स्वराज्ये निरीतिभावं गमिते सति। निरीतिभावम् ईतिभावं निरीतिभावम् ईति ईतयः इति क्लेशाः। हम्म षड्विधाः क्लेशाः उच्यन्ते। अतिवृष्टिरनावृष्टिः शलभाः मूषिकाः खगाः प्रत्यासन्नाश्च राजानः षडेते ईतयः स्मृताः इति। नाम अतिवृष्टिः ओवर् रेन्स् फ्लड्स्, अनावृष्टिः ड्राट्, शलभाः नाम क्रिकेट् इत्युच्यते खलु। आम्। शलभानां यदि दा इदं भवति, अधिकतया आगच्छन्ति चेत् तर्हि सस्यं नश्यति। हम्म। हम्म शलभाः मूषिकाः रोडेण्ट्स्, खगाः बहु अधिकतया यदि पक्षिणः अपि आगच्छन्ति चेत् सस्यं नश्यति। अ? ते आगत्य सस्यं सर्वं भक्षयन्ति। प्रत्यासन्नाश्च राजानः। प्रत्यासन्नाः नाम इदानीं ये समीपवर्तिनः राजानः यदि युद्धाय आगच्छन्ति, हम्म युद्धाय यदि नाम इदानीं समीपवर्तिनः अस्माकं यथा उच्यते खलु, सो नैबरिङ्ग् स्टेट्स् इफ् दे आर् वेजिङ्ग् वार् अगेन्स्ट् यू इति। नाम एते एते षट् ఈతయः इति एतेषां క్లేశాः। మనకి తెలుగులో ఈతి బాధలు అని ఒక శబ్దం ఉంది. हम्म। ఈతి బాధలు అంటే ఇట్లాంటివే, నీళ్లు లేకపోవటం, తిండి లేకపోవటం ఇట్లా. తర్हि అనేన अतिवृष्टिः। किं भवति? अतिवृष्टिः अनावृष्टिः शलभाः मूषिकाः खगाः इति इदं सर्वं परम्परया आहारस्य आहारस्य अभावं प्रति कारणं भवति। जलं प्रति वा जलस्य अभावं प्रति वा आहारस्य अभावं प्रति वा कारणं भवति। प्रत्यासन्नाश्च राजानः इति प्राणस्य हानिः इति इमे सर्वेपि क्लेशाः।
किन्तु अनेन नलेन समग्र समग्रे स्वस्य राज्ये निरीतिभावं प्रापितवान्। निरीतिभावं नाम न विद्यन्ते ईतयः। तर्हि ईतिबाधानाम् अभावं गमिते सति प्रापिते सति अतिवृष्टयः निवारिताः। निवारिताः अतिवृष्टयः स्वराष्ट्रात् निराकृताः। स्वस्य राज्ये इदानीं तस्य निवारणम् अभवत् अतिवृष्टिना। तर्हि अतिवृष्टीनां स्वराज्ये कुत्रापि स्थानं नास्ति। हम्म। तर्हि कुत्र इदानीम् अतिवृष्टयः गताः इत्युक्तौ अनन्यसंशयाः सत्यः। अन्यसंशयः आश्रयः नास्ति तस्य। किमर्थम्? अस्य राज्ये तु स्थातुं न शक्नुवन्ति। तर्हि अतिवृष्टयः कुत्र गत्वा तिष्ठन्ति इत्युक्तौ शत्रुराज्यस्त्रीणां आ, नयनेषु तिष्ठन्ति। अतिवृष्टयः शत्रुराज्यस्त्रीणां नयनेषु तिष्ठन्ति इत्यस्य अभिप्रायः कः? ते रुदन्ति इत्यभिप्रायः। किमर्थम्? अनन्यसंश्रिताः सत्यः नाम तेषाम् अन्यः आश्रयः नास्ति इति कृत्वा प्रतीपभूपालः नाम किं परराज्यक राज्यस्य राजा नाम राज्ञां मृगीदृशां नाम मृगनयना विशिष्टानां कान्तानां नाम तेषां स्त्रीणां नयनं मृगनयनवत् भवति इति उच्यते। नाम डियर् ऐस् द्रष्टुं सम्यक् भवति। तेषां दृशः नयनानि न तत्यजुः, नूनं न तत्यजुः। नाम किमर्थम् इत्युक्तौ नलेन शत्रुराजानः सर्वेपि हताः। तर्हि राजानः हताश्चेत् तेषां स्त्रीणां तु भवत्येव रोदनम् इति। नलनिहतभर्तृकाः सत्यः राजपत्न्यः सततं रुरुदुरिति भावः। तर्हि अस्य अतिवृष्टिः तेषां नयनेषु गतं यतः अस्य राज्ये स्थातुं न शक्नुवन्ति इति कृत्वा। हम्म, सम्यक् अस्ति। हम्म। निरीतिभावम् अनन्यसंश्रयाः प्रतीपभूपालमृगीदृशाम्। अत्र महीतले इत्यस्य अर्थः कः? महीतले नाम स्वराज्ये। महीतलं नाम हा, वस्तुगत्या किं? भूमिः इत्यर्थः। आमाम्। किन्तु भूमिर्नाम कस्य भूमिः? समस्तभूमिः इति न, समग्रराज्ये इत्यर्थः। हम्म, अस्तु। निरीतिभावः, ईतेः भावः इति न भावः। तथा न। हा, तस्य निरीतिः इति आदौ वक्तव्यम्। न विद्यन्ते ईतयः यस्मिन् तत् निरीतिः। यस्मिन् तत् निरीतिः तस्य भावः निरीतिभावः। न विद्यते इतिः इति निरीतिः। हम्म। तस्य भावः निरीतिभावः। निरीतिभावम् अनन्य संश्रिताः संश्रयाः। आ, अन्यास् अन्याश्च ते न अन्याश्च ताः न न संशयाः। अन्यः संश्रयः न विद्यते। अन्यः संश्रयः यस्याः। हम्म। महिलाः इति दृशः अस्तु। इति खलु। हा, अतिवृष्टयः। अतिवृष्टयः अतिवृष्टि। अनन्यसंश्रयाः सत्यः इति। अतः न विद्यते अन्यः संश्रयः यासान्ताः अनन्यसंश्रयाः। न विद्यते आ, अन्य अन्यसंशयाः अन्यः यासां संशयः ताः अनन्यसंशयाः। हम्म। अत्र प्रतिभूपालमृगी प्रतीपः नाम इदानीं प्रतीपभूपाल। प्रतिपक्षः इत्यर्थः। प्रतीपश्चासौ भूपालश्च प्रतीपभूपालः। प्रतीपश्चासौ भूपालश्च प्रतीपभूपालः। अ, आ, तेषां मृगाः इति अ, आगच्छति। तेषां मृगाः
प्रतीपभूपालमृगाः आम्, ईदृ आ, मृगीदृशः इत्येव स्वीकर्तव्यम्। ईदृशः प्रतीपभूपालानां मृगीदृशः, प्रतीपभूपालमृगीदृशः। प्रदीपभूपालानां मृगीदृशः प्रतीपभूपालं मृगीदृशः तत्यजुः इति त्यजहानौ इति धातुः। त्यजतु तत्याज तत्यजतुः तत्यजुः इति भवति। अस्तु हम्म? एतस्य पदस्य इत्युक्ते प्रतीपभूपालमृगीदृशम् इत्यस्य पदस्य नाम अर्थं किं प्रति भवति शत्रुराज कान्तानाम् इत्यर्थः। शत्रुराजस्त्रीणाम्। अस्तु आ, प्रतीपभूपालः इत्युक्ते शत्रुराजः शत्रुराज राजाः तेषां मृगीदृशः नाम स्त्रियः इति। मृगनयनाः स्त्रियः इत्यर्थः। अस्तु मृगणयनाः स्त्रियः एकवारं श्लोकं पठतु। प्रदीपभूपालमृगीदृशः अस्तु अ, निवारितास्तेन महीतलेऽखिले निरीतिभावं गमितेऽतिवृष्टयः न तत्यजुर्नूनमनन्यसंश्रयाः प्रतीपभूपालमृगीदृशां दृशः